कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ सर्वेश्वराय नमः। सुमुखैत्यैकदन्तैत्यकविलोकचकर्णिकलम्बोदरक्ष विकटो विघ्नराजो विनायकः धूमकेतो गणाध्यक्षं बालचन्द्रो गजाननः वक्रतुण्डाशूर्पकर्णो हेरम्बस्कन्दपुरुषषोडशैतानि नामानि आपठेतु नियादपि विद्यारम्भे विवाहेश प्रवेश निर्गमे तदा सङ्ग्रामे तद्वकार्येषु सर्वदा तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे अंग्रिगस्मरामि यस्यो नाम रूपाभ्यां या देवी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ शशिपुरन्दराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। उमामहेश्वराभ्यां नमः। ओम सीतारामाभ्यां नमः। अंदर पूर्वक नमस्कार చేసుకోండి। ओम भूदेवी वसुंधरा देवताभ्यां नमः। ओम भूदेवताभ्यां नमः। మీ ఊరి గ్రామ దేవతకు నమస్కరించుకోండి మనసులో। ఓం గ్రామ దేవతాభ్యాం నమః। మీ కుల దేవతకు నమస్కరించుకోండి। ఓం కుల దేవత నవగ్రహ దేవతాభ్యాం నమః। ఆదిత్యాయ నవగ్రహ నారాయణాయ స్వాహ మాధవాయ స్వాహ గోవిందాయ నమః। వదిలేసి गोविंदाय नमः मृगाय नमः अक्षताय नमः संघर्षाय नमः प्रद्युम्नाय नमः दामोदराय नमः वासुदेवाय नमः वामनाय नमः ऋषिकेशाय नमः श्रीधराय नमः मधुसूदनाय नमः दोक्षदाय नमः कृष्णाय नमः कृष्णपरब्रह्मणे नमः। ओम हरये नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिपालकाः एतेषां विरोधे नमः ब्रह्मकर्म समारभे। प्राणायाम పెట్టుకోండి అందరూ। ओम भूः ओम वः ओम स्वः ओम महः ओम जनक ओम तपक ओम सत्यं ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् मा ज्योतिरसुं ब्रह्मभूर्भुवस्सु वरं भूर्भुवस्सु वरुं। मम पार्थ समस्त दुरितक्षारणं श्रीं